वेङ्कटेश द्वादशनामस्तोत्रम्। अस्य श्रीवेङ्कटशब्दा दशनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्रीवेङ्कटेश्वरो देवता इष्टार्थे विनियोगः। नारायणो जगन्नाथो वारिजासानवन्दितः स्वामी पुष्करिणीवासी शङ्खुचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यः कमलायतलोचनः इन्दिरापतिगोविन्दः चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्युक्तदुःखनिर्मुक्तो धनधान्यं समृद्धिमान् जनवश्यं राजवश्य सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्।